श्रीगुरुभ्यो नमः। मूकपञ्चशती आर्यशतकं 21 to 24। 21 पुरत कदानु करवै पुरवैरिविमर्द पुलकिताङ्गलतां पुनतीं काञ्ची देशं पुष्पायुध वीर्य सरस परिपाटीम्। 22 पुण्या कापि पुरन्ध्री पुंकित कंदर्प संपदा वपुषा पुलिनचरी कंपायाः पुरमथनं पुलकनि चुलितं कुरुते। 23 तनिमाद्वैतवलग्नं तरुणारुण संप्रदाय तनुलेखं तटसीमनि कंपायाः तरुणिम सर्वस्वम् आद्यम् अद्राक्षम्। 24 पौष्टिककर्म विपाकं पौष्पशरं सविध सीम्नि कंपायाः अद्राक्षम् आत यौवनम् अभ्युदयं काञ्चिदर्ध शशिमौलेः। पुरतः कदानु करवै पुरवैरिविमर्द पुलकिताङ्गलतां पुनतीं काञ्चिदेशं पुष्पायुधवीर्य सरस परिपाटीं पुण्या कापि पुरन्ध्री पुंकित कंदर्प संपदा वपुषा पुलिनचरी कंपायाः पुरमथनं पुलकनि चुलितं कुरुते। तनिमाद्वैतवलग्नं तरुणारुण संप्रदाय तनुलेखं तटसीमनि कंपायाः तरुणिम सर्वस्वम् आद्यमद्राक्षं पौष्टिककर्म विपाकं पौष्पशरं सविधसीम्नि कंपायाः अद्राक्षम् आत यौवनम् अभ्युदयं काञ्चिदर्ध शशिमौलेः।